नमस्कारः। मातृशक्तये अभिवादनपूर्वकमेव आत्मशक्तिस्वरूपेभ्यः भवद्भ्यः दर्शकेभ्यः विनम्रम् अभिवादनम्। संजयोऽहम्। प्रकृति पुरुष स्वरूपिणः एव अभिनन्द्यन्ते मयापि भवन्तो दर्शकाः। अहमस्मि रेखा। व्यतीतः सप्ताहस्तु स्त्रीशक्तेः गौरवख्यापकः अन्ताराष्ट्रीय महिला दिवस पर्व लसितः अवर्तत। उल्लासमयः सन्नपि उत्सवोऽयं निःशेष मानव जातये एकात्मतायाः पावन सन्देशप्रदः प्रतिभाति। दुर्जनतायै नात्र किमपि स्थानं, यतोहि दुर्जनः परिहर्तव्यः विद्ययालङ्कृतोऽपि सन् मणिना भूषितः सर्पः किमसौ न भयङ्करः। दुर्जन व्यक्ति की संगति से सदैव दूर रहना चाहिए, चाहे उसमें कितने ही गुण क्यों ना हो, क्योंकि मणिधारी होते हुए भी सांप जहरीला ही बना रहता है। One must always shun the company of the wicked, however high skills they might possess, just as a snake with a shining pearl on his head is still lethally poisonous. नूनं विद्यापि एकात्मतां सुजनतां चैव शिक्षयति। संजय, इदानीन्तने तु काले यथार्थतः एव विश्वं प्रविधि प्राबल्य कारणात् एककुटुम्बमिव सम्पृक्तमस्ति। अतश्चैव दिगदिगन्तरीयाः घटनाक्रमाः अपि अस्मत् सम्बन्धिनः एव लक्ष्यन्ते। पञ्चराज्येषु सद्यसम्पन्न विधानसभा निर्वाचनेषु भारतीय जनता पार्टी दलेन प्रचण्ड विजयोऽधिगतः। उत्तरप्रदेश उत्तराखण्डयोः विधानसभयोः भाजपादलेन प्रत्येकं प्रायः 75% मितानि स्थानानि जितानि। अपरतः पञ्जाबे कांग्रेस दलेन पुनः शासनाधिकारः अवाप्तः। प्रधानमन्त्रिणा नरेन्द्र मोदिना भाजपाध्यक्षेण अमितशाहेन च विजयार्थं समेऽपि जनाः अभिनन्दिताः। गृहमन्त्री राजनाथ सिंह मध्यप्रदेश रेलयान विस्फोटस्य लखनऊ संघर्षस्य च विषये राष्ट्रियान्वीक्षणाभिकरणद्वारा अन्वीक्षणविधानाय लोकसभायाम् उदघोषयत्। सैफुल्ला इत्याख्यस्य व्यापादित आतङ्कवादिनः पार्थिव वपुषः अस्वीकारविषयिणी तदीयपितुः उक्तिरपि गृहमन्त्रिणा प्रशंसिता। छत्तीसगढ़ राज्ये नक्सल प्रभाविते सुकमा जनपदे नक्सलवादिभिः विहिताक्रमणे केन्द्रीय आरक्षिबलस्य 12 भटाः हुतिङ्गताः, अपरे च 3 व्रणिताः। व्रणितभटाः उपचारार्थं रायपुरे प्रेषिताः। घटनानन्तरं नक्सलविरोधि कार्यजातं वेगमापादितम्। प्रधानमन्त्रिणा गान्धीनगरे स्वच्छशक्तिपुरस्काराः वितरिताः। अशेषदेशात् आगतानां ग्रामप्रधानमहिलानां सम्मेलनमपि प्रधानमन्त्रिणा सम्बोधितम्। तेनोक्तं यत् भ्रूणहत्या कुप्रथां निर्मूलयितुं महिलाप्रधानानां विशिष्टभूमिका वर्तेत। अतः प्राक् श्रीमोदिना सोमनाथमन्दिरे भगवान् भूतभावनोऽपि समर्चितः। डीडी न्यूज़ वाहिन्यां प्रसार्यमाणस्य तेजस्विनी इति कार्यक्रमस्य शतकीय संस्करणपूर्तौ समायोजितसमारोहे केन्द्रीय सूचना प्रसारण मन्त्री वेङ्कय्या नायडुः राष्ट्रस्य विकासे महिलानां भूमिकावर्धनाय तासाम् अभ्युन्नति सशक्तीकरण समानता विषये सविशेषं प्रत्यपादयत्। सुदीर्घ संघर्षस्य अनन्तरम् अधिगतलक्ष्याः तेजस्विन्यो महिलाः अस्मिन् अवसरे बहुमानिताः। भारतीय नौसैन्यबलस्य INS विराट् इति विमानवाहि पोतः कार्यप्रयोगान् निस्सारितः। नौसैन्यबलेन 30 वर्षात्मकाय प्रदीर्घावधये प्रयुक्तः एषः हि अत्याधुनिकसौविध्यान्वितः द्वितीयः विमानवाहि पोतः आसीत्। अचिरमेव महाराष्ट्रे नागपुरस्थे कविकुलगुरु कालिदास संस्कृत विश्वविद्यालये सम्पन्ने 7मे दीक्षान्त महोत्सवे केन्द्रीय मानव संसाधन विकास मन्त्री प्रकाश जावडेकरः मुख्यातिथित्वं निरभत्। अस्मिन् समारोहे 250 छात्रेभ्यः शोधार्थिभ्यश्च उपाधयो वितरिताः। संयुक्तराष्ट्र शैक्षिक वैज्ञानिक सांस्कृतिक संघटनेन मार्च मासस्य 2 दिने पेरिस नगरस्थे संघटन मुख्यालये फ्रांस देशीय वैदिक महासंघस्य उद्घाटनं विहितम्। कार्यक्रमे भारतस्य रुचिका कम्बोज स्वामी वीतमोहनदा च सहभागिनौ आस्ताम्। वार्ताक्रमेष्वेव विशिष्टैका अपरा वार्ता अत्र अवधेयास्ति। योगदा सत्संग संस्थया 100 वर्षात्मकः कार्यकालः यापितोऽस्ति। भारतीय दिव्य परंपरायां योगस्तु अन्यतमः इत्यत्र नास्ति संदेहः।
भारतवर्षस्य महर्षिभिः साधनया विकसितं देहस्य मनसः आत्मनश्च संयोगद्वारा स्थायी सुखप्रदायी विज्ञानमिदं। तत्रापि क्रियायोगः योगस्य शुद्धतमपरम्परासु विशिष्टः। अस्य प्रकारविशेषस्य च प्रवर्तनं विशेषरूपेण योगदात् सत्सङ्गसंस्थायाः गुरुभिः कृतं वर्तते। योगदात् सत्सङ्गसंस्थायाः स्थापना परमहंस योगानन्देन सप्तदशोत्तरनवदशशताब्दे कृतासीत्। अस्याश्च उद्देश्यं विश्वस्मिन् क्रियायोगस्य प्रचारः प्रसारः आसीत्। अद्यावधि विश्वे 17 केन्द्रेभ्यः समाजजनाः अस्य कल्याणकारिप्रवृत्तेः लाभान् स्वीकुर्वन्तः शान्तिप्रेम्णोः मार्गे अग्रसराः सन्ति। योगदात् सत्सङ्गसंस्थायाः शतवर्षपूर्त्यवसरे वर्षेऽस्मिन् मार्च मासस्य 7 दिनाङ्के विशिष्टकार्यक्रमः समनुष्ठितः, यस्मिन् प्रधानमन्त्रिणापि भागो गृहीतः। अवसरेऽस्मिन् विशिष्टप्रैषमुद्राङ्कम् उद्घाटयता श्रीमोदिना क्रियायोगः दिव्यान्तरङ्गयात्रात्वेन प्रतिपादितः। कुछ लोग हैं जो मुक्ति के मार्ग को प्रशस्त करने का प्रयास करते हैं, लेकिन योगी जी की पूरी यात्रा को देखें तो वहां मुक्ति के मार्ग की नहीं, अंतर यात्रा की चर्चा है। आप भीतर कितने जा सकते हैं। प्रधानमंत्री श्री मोदी अवसरेऽस्मिन् परमहंस योगानन्दस्य जीवनयात्राम् अनुसर्तुम् उद्बोधितवान्। दुनिया ने जिस तराजू को कभी जाना नहीं, पहचाना नहीं, भारत की पहचान का एक और मानदंड है, एक तराजू है, और वही भारत की ताकत है। वो है भारत का अध्यात्म। क्रियायोगः शरीरं मनः आत्मानञ्च एकीकृत्य सुखमय जीवनार्थं मार्गं प्रशस्तीकरोति। अद्य विश्वस्मिन्नपि विश्वे लक्षशो जनाः अस्याः सनातनपरम्परायाः लाभं स्वीकुर्वन्ति, या हि भारतीयमहर्षिभिः विश्वाय उपपादिता। योगविद्या तु विश्वस्मिन्नपि विश्वे भारताय विशिष्टप्रतिष्ठा प्रदायनी अस्ति। एवमेव नाट्यविद्यापि उत वा नाट्यकलापि भारतीयानां कृते विशेषप्रतिष्ठारूपिणी अभिज्ञायते। भारतीयो जनः नाट्यं च परस्परम् अविच्छिन्नसम्बन्धरूपेण प्रकीर्त्यते। इमामेव विशेषतां लक्ष्यीकृत्य राष्ट्रियसंस्कृतसंस्थानेन अनतिचिरमेव वार्षिकः नाट्यमहोत्सवः आयोजितः। नाटकं संस्कृतसाहित्यस्य एकं गौरवपूर्णम् अङ्गमस्ति। यथा चित्रं भिन्नभिन्नवर्णानां सम्मिश्रणेन सहृदयदर्शकानां हृदयेषु अद्भुतरसस्य स्रोतः प्रवाहयति, तद्वदेव नाटकमपि अभिनयवेशभूषा नेपथ्यादीनां यथोचितसंयोजनेन दर्शकानां हृदयपटलेषु चिरप्रभावम् आदधाति। सद्य एव राष्ट्रियसंस्कृतसंस्थानेन राष्ट्रियस्तरे अन्तःपरिसरीयस्पर्धात्मकः 14 नाट्यमहोत्सवः नवदिल्ल्यां समायोजितः। चतुर्दशेऽस्मिन् नाट्यसमारोहे 50-उत्तरशततमं नाटकम् अत्र भवति। अनेन कार्यक्रमेण प्रायशः संस्कृतस्य प्रसार एव नास्ति, सरलरूपेण सामाजिकाः परस्परं व्यवहर्तुमपि शक्नुवन्ति। तत्र हि विविधपरिसरीयैः तत्तत्प्रदेशीयसंस्कृतिप्रभावभरितैः अनूचानैः समसामयिकनाट्यकृतीनां मञ्चनेन सहृदयसमाजः अविरलनाट्यानन्दरसे अवगाहितः। शृङ्गेरी स्थितः श्री राजीव गांधी परिसरः पंडित राजीयम् इति नाटकार्थं तृतीयपुरस्कारेण, त्रिशूरस्थो गुरुवायूर परिसरः संयोगिता स्वयंवर नाटकार्थं द्वितीयसम्मानेन, भोपाल परिसरश्च तण्डुलप्रस्थीयं नाटकार्थं प्रथमपुरस्कारेण सभाजिताः।
वाचिक आंगिक सात्विक आहार्यादिभिः अभिनवैः नाट्यशास्त्रस्य सुदीर्घ परम्पराः सम्पोषयन्तः समुज्जीवयन्तः इमे कुशीलवाः निश्चप्रचमेव संस्कृतभाषायाः संरक्षकभटाः वर्तन्ते। छायांकनकारेण आरबी सिंहेन सह अहं सुनील जोशी, डीडी न्यूज़, नवदिल्ली। रेखे नाट्यरंगेन रंजिताः अस्मदीय दर्शकाः सम्प्रति होलिकोत्सवरंगेनापि रञ्जनीयाः। संजय, मोदनं भवतु, किन्तु आदौ तु शिक्षणं। तत्र तु सन्धिविचारः अद्य विशदीक्रियते गुरुवर्येण। नमः भवद्भ्यः भवतीभ्यश्च। अद्य पुनः वार्तावल्याः संस्कृत शिक्षण क्रमे भवतीनां च हार्दं स्वागतम्। एतत् दधि, एतत् जलम्, अहं चषके दधि जलयोः मेलनं करोमि। एतत् किं जातं? तक्रं, मेलनं सन्धि, एतत् पत्रम्, एतानि पत्राणि, पत्राणाम् आवरणस्य च संयोगेन पुस्तिका। संयोगः सन्धिः, यथा अ इत्यनयोः संयोगेन आ, एवमेव इ इत्यनयोः संयोगेन ई, एवमेव उ इत्यनयोः संयोगेन ऊ। एषा दीर्घसन्धि, यथा अ इत्यनयोः संयोगेन एवमेव आ इत्यनयोः संयोगेन इ इत्यनयोः संयोगेन एवमेव ई इत्यनयोः संयोगेन उ इत्यनयोः संयोगेन उ इत्यनयोः संयोगेन उ इत्यनयोः संयोगेन अपि रि इत्यनयोः संयोगेन सम्यक्। यथा हिमालयः, तथापि, तथा अपि, एवमेव इ इति यथा परीक्षा, एवमेव कवीन्द्रः, एवमेव उ इति ऊ, यथा सूक्तिः, गुरु उपदेशः इति दीर्घसन्धि इति दीर्घसन्धि। अधुना गुणसन्धि। अ इ मिलित्वा इति तथैव आ इ इति मिलित्वा ए, एवमेव अ उ इति मिलित्वा ओ, तथैव आ उ मिलित्वा ओ, एवमेव अ रि इति मिलित्वा अर्, किं भवति? शोभनं। यथा नर इन्द्रः, रमेशः, रमा ईशः, एवमेव अ उ इति मिलित्वा ओ, यथा सूर्योदयः। हितोपदेशः, हित उपदेशः, एवमेव अ रि मिलित्वा अर्, यथा देवर्षि, देव ऋषि इति देवर्षि। एषा रेचनिका, होलिका उत्सवः, होलिका आ उ इति मिलित्वा रङ्गः, रङ्गोत्सवः, एतत् रक्तचूर्णम्, होलिकोत्सवे रक्तचूर्णेन जना खेलन्ति। होलिकोत्सवे पीतचूर्णेन अपि जना खेलन्ति। होलिकोत्सवे रेचनिकया जना परस्परं खेलन्ति। साम्प्रतम् एकं गीतं। वसन्तोत्सवः होलिकोत्सवः, रङ्गोत्सवः वसन्तोत्सवः,
प्रकृति नवा नवा संजाता जीवा प्रफुल्लिता संजाता वसंतोत्सवा होलिकोत्सवः रंगोत्सवः वसंतोत्सवः विद्यालये परीक्षा समयः छात्राणां च प्रतीक्षा समयः तथापि हृष्टा युवकः छात्रः वसंतोत्सवः होलिकोत्सवः रंगोत्सवः वसंतोत्सवः करे कस्यचित् रक्तः वर्णः करे कस्यचित् पीतः वर्णः करे कस्यचित् रेचनिका च वसंतोत्सवः होलिकोत्सवः रंगोत्सवः वसंतोत्सवः साधु संपन्नायं कक्षा आगामी सप्ताहे पुनः मेलिष्यामः तावत्पर्यन्तं नमस्कारः। अहो शिक्षणक्रमेपि होलिकोत्सवस्य वर्णोल्लासः। संजय, वर्णोल्लासस्तु वार्तावल्यामेव वर्तते। कथय, किमस्ति अन्यत् उल्लासकरं? कथयामि, न हि त्वं। न हि अहं? किमेतत्? त्वं नहि, न हि त्वम्। अस्तु। भारतीय चलचित्र जगतः अग्रे गण्यभिनेत्रीषु तेजोमय नक्षत्रमिव परिगण्यते अभिनेत्री नर्गिस दत्तः। प्रायः दशाब्दद्वयव्यापिनी अभिनयजीवने तस्याः अनुपमलावण्येन सहैव तदीया भावकुलतापि लोकानां कृते चिरप्रकीर्तनीया सिद्धा। आह्वानात्मकभूमिकानां चयनसन्दर्भे नर्गिस दत्तः खलु स्वसामयिकी आद्या अभिनेत्री उदीर्यते। जागो मोहन प्यारे जागो, नवयुग चूमी नैन तिहारे जागो जागो मोहन प्यारे। सर्वांगीण कला संपन्ना अभिनेत्री नर्गिस दत्तः। जब चित चंचल होता है, मन गिरने लगता है, तो उसे बस में लाने के लिए प्रायश्चित करना जरूरी है। एकैकापि भूमिका अनया स्वीय संवेदनशीलाभिनयेन मूर्तरूपताम् आपादिता। दम भर जो उधर मुँह फेरे ओ चंदा, मैं उनसे प्यार कर लूंगी, बातें हजार कर लूंगी। अभिनय कला हि नर्गिस कृते आनुवांशिक गुणरूपा आसीत्। तलाशे हक् चलचित्रे बालकलाकारत्वेन आविर्भूय वयसः 6 एव वर्षे तया स्वीयमभिनय जीवनम् आरब्धम्। महबूब खान निर्मितात् तकदीर चलचित्रात् च तस्याः नायिकारूपं प्राकाश्यं गतम्। मेरे जीवन का पहला सिंगार, मेरे जीवन का पहला सिंगार, मेरी सखियों को होगा मनार। नर्गिस राजकपूरयोः युगलं हिंदी चलचित्रजगतः सर्वाधिक लोकप्रिययुगलेषु विशेषस्थानम् आधत्ते। अमुना युग्मेन आग, बरसात, आवारा, श्री 420, चोरी चोरी आदिषु नाना चलचित्रेषु स्वीयम् अभिनय साफल्यं प्रमाणितम्। प्यार हुआ इकरार हुआ है, प्यार से फिर क्यों डरता है दिल। कहता है दिल रास्ता मुश्किल, मालूम नहीं है कहाँ मंजिल। कहता है दिल रास्ता मुश्किल, मालूम नहीं है कहाँ मंजिल। मदर इंडिया चलचित्रं हि नर्गिस दत्तस्य अभिनय जीवने अत्युत्कृष्ट चलचित्रं सिद्धम्। अत्र हि तया अभिनीता राधा इति नायिका भारतीय नारीवर्गस्य संघर्ष परिपूर्ण जीवनगाथामेव सामर्थ्येन स्फुटीकरोति। मेरे बच्चे भूखे, मुझे खाना दिलाना।
मुझे खाना दे। अस्मिन्नेव च चलचित्रे सा परिचयमगात् सुनीलदत्तेन सह, येन सह सा अनन्तरं परिणयसूत्रे निबद्धा। सामाजिककार्येष्वपि नर्गिसदत्तः नितरां सक्रिया आसीत्। निरुपमलावण्यं चैतन्यमयाभिनयं च नर्गिसविषये इयमेव उक्तिः सार्था अस्ति। किमिव हि मधुराणां मण्डनं नाकृतीनाम्। कच्चे पक्के बाल हैं उसके, मुखड़ा है सुहाना ये चकदाना। कच्चे पक्के बाल हैं उसके, मुखड़ा है सुहाना ये चकदाना। बोलो क्या? बोलो बोलो। बुड्ढी भुट्टा। भावोत्कटभिनयेन नारीणां विविधभूमिकाः सर्वात्मना सञ्जीवन्ती नर्गिसदत्तः कलानुरागिणां मनोराज्येषु सदैव अनभिषिक्त साम्राज्ञी पदासीना विराजते। शतावधानि जनमेव नाना कलावधायिनी अभिनेत्री एषा। अनयैव च अभिनीतं चिरस्मरणीयं गीतमेकमस्ति अस्मदीयं सद्यस्तनं स्पर्धागीतम्। दुनिया में हम आए हैं तो जीना ही पड़ेगा, जीवन है अगर जहर तो पीना ही पड़ेगा। दुनिया में हम आए हैं तो जीना ही पड़ेगा, जीवन है अगर जहर तो पीना ही पड़ेगा। अस्य च गीतस्य अनुवादप्रेषणाय अन्तिमावधिः आसन्नः एव अस्ति। प्रतीक्षामहे वयम्। रेखे, दर्शकैः सह अस्मदीयः संवादः पत्रोल्लेखं विना अपूर्णः एव प्रतीयते। तर्हि कस्यास्ति पत्रम् अद्य उल्लेखनीयम्? वार्तावल्याः नियमितदर्शकः डॉक्टर आशीष कुमारः लिखति यत् वार्तावल्यां प्रस्तूयमाणाः सकलकार्यक्रमाः रोचकाः ज्ञानवर्धकाश्च भवन्ति। एभिश्च संस्कृतम् अजानन्तोऽपि जनाः लाभान्विताः भवन्ति। संजय होलिकोत्सवः पदमादधाति। यथा च शिक्षणक्रमे उक्तं कालोऽयं विद्यार्थिनां प्रतीक्षासमयः, तर्हि एते सर्वे शुभकामनाभिः अभिशंसनीयाः। सम्यक् एतत्, परन्तु केवलम् अध्ययनमेव मा स्यात्, किञ्चित् मनोविनोदः अपि आवश्यकः। मनोविनोदः? मा परित्रासेत् छात्रदर्शकान्। प्रस्थेयम् अधुना होलिकोत्सवस्य उपकल्पनार्थम्। चलामि रेखे, परं दर्शकाः शृणुता शृणुता होलिकायोजन जातम् अभ्यासाधिक्य जातं वा गात्रजाड्यम् अपनेतुं मनोविनोदिनीं गीतिमेकां शृण्वन्तु। नमो नमः। स्वन चाकाशवाणी में शुक्र निशाना चिरव्यापिनी केशन्यासोत्कहं श्रृंगारोत्सुका एषा शुक्र निशाना चिरव्यापिनी मया नृत्यमञ्चे सम्प्राप्तं सर्वं न धनमङ्के परमङ्के हि प्रियत्वं हे प्रियत्वमेव प्रियनापेक्षे रूप्यकाणि निशिनन्दनाय भाति सरसं प्रियनापेक्षे रूप्यकाणि निशिनन्दनाय भाति सरसं तावन्नापेक्षे नारीणां रक्तं स्वर्णप्रिये यावदनुभवामि मन्दं कुरुधिग्धं धं प्रिये तावन्नापेक्षे नारीणां रक्तं स्वर्णप्रिये यावन्नृत्यमञ्चे भवविनिर्मुक्ता अनियन्त्रिते क्रम चाकाशवाणीमिदं शने दिनं न चिरव्यापकं नखरागोत्कहं पदत्राणोत्सुका इदं शने दिनं न चिरव्यापकं मया नृत्यमञ्चे सम्प्राप्तं सर्वं न धनमङ्के परमङ्के हि प्रियत्वं हे प्रियत्वमेव प्रियनापेक्षे रूप्यकाणि निशिनन्दनाय भाति सरसं प्रियनापेक्षे रूप्यकाणि निशिनन्दनाय भाति सरसं तावन्नापेक्षे नारीणां रत्नं स्वर्णप्रिये यावदनुभवामि मन्दं कुरुधिग्धं धं प्रिये तावन्नापेक्षे नारीणां रत्नं स्वर्णप्रिये यावन्नृत्यमञ्चे भवविनिर्मुक्ता अनियन्त्रिते